हरिः ओम् नमः सर्वेभ्यः अद्य विंशति उत्तर द्विसहस्रतमवर्षस्य मार्च् मासस्य अष्टाविंशतितमे दिनाङ्के गीताप्रवेशस्य प्रथमभागस्य त्रयस्त्रिंशत्तमकक्षार्थं सर्वेभ्यः स्वागतम् अस्तु इदानीं तत्र प्रथमम् अस्माभिः तत्पुरुषसमासः दृश्यते अत्र तत्पुरुषसमासः इत्युक्ते अस्य समासस्य लक्षणं भवति प्रायः उत्तरपदार्थप्रधानः तत्पुरुषसमासः इति उच्यते सीतापतिः तत्र पति इति तत्र प्राधान्यं वर्तते अतः पति इति उत्तरपदमपि वर्तते अतः सः तत्पुरुषसमासः इति सामान्यलक्षणं वर्तते अत्र प्रायः इति शब्दः अस्ति इति कारणेन कदाचित् पूर्वपदार्थस्यापि प्राधान्यं भवितुम् अर्हति इति जानीमः अग्रे लिङ्गं किं भवति अत्र द्वयोः पदयोः योजने समस्तपदनिर्माणं क्रियते अन्तिमसमस्तपदस्य किं लिङ्गं भवितुम् अर्हति इत्युक्ते उत्तरपदस्य यल्लिङ्गं भवति तल्लिङ्गं तत्र समस्तपदस्य भवति उदाहरणार्थं सीतायाः पतिः अत्र पति इति उत्तरपदं तत्र सीतापति इत्यत्र पति उत्तरपदस्य पुंलिङ्गत्वं सीतापति इति समस्तपदस्य अपि भवति अतः सीतापतिः इति पुंलिङ्गपदम् अतः पुंलिङ्गानुसारं तत्र विभक्तिरूपाणि भवन्ति अतः सर्वदा तत्पुरुषे उत्तरपदानुगुणं लिङ्गं भवति स अयं सामान्यविषयः अग्रे पुनः तत्पुरुषसमासे अपि भेदाः भवन्ति यथा पूर्वं मया गतकक्षायाम् उक्तं अत्र अस्मिन् गीताप्रवेशप्रथमभागे सम्पूर्णसमासस्य अध्ययनम् अस्माभिः न क्रियते इति यत्र केवलम् अत्र समासस्य परिचयः एव दीयते अतः अत्र सर्वेषां समासानां भेदाः के सन्ति पुनः प्रत्येकं भेदस्यापि तत्र उदाहरणानि दीयन्ते पुनः यदि पाठस्य अन्ते यदि यत्किमपि पदं शृणुमः तत् पदम् अस्मिन् समासे भवति इति यदि शृणुमः तदानीम् अस्माभिः अवगन्तुं सरलतां भवति इति कारणेन अत्र केवलं परिचयः एव अस्मिन् पाठे भवति अस्तु इदानीं तत्र तत्पुरुषसमासस्य भेदाः अत्र तत्पुरुषः चतुर्थः भवति प्रथमभेदः सामान्यः तत्पुरुषः द्वितीयः कर्मधारयः तत्पुरुषः तृतीयः द्विगुः तत्पुरुषः चतुर्थः ञञ् प्रभृतयः तत्पुरुषः इति अत्र तत्पुरुषः इति सर्वत्र वक्तव्यमिति नास्ति सामान्यः कर्मधारयः द्विगुः नञ् प्रभृतयः इति सामान्यः इति सामान्यतत्पुरुषसमासः इति उच्यते स एवं चत्वारः भेदाः तत्पुरुषे सन्ति पुनः प्रत्येकं भेदस्यापि पुनः उपभेदाः अपि तत्र भवन्ति अत्र सामान्यतत्पुरुषे पुनः सप्तभेदाः भवन्ति प्रथमा तत्पुरुषसमासः द्वितीया तत्पुरुषसमासः तृतीया तत्पुरुषसमासः चतुर्थी तत्पुरुषसमासः पञ्चमी तत्पुरुषसमासः षष्ठी तत्पुरुषसमासः सप्तमी तत्पुरुषसमासः तथैव कर्मधारये अपि पुनः भेदाः सन्ति विशेषणपूर्वपद कर्मधारयः विशेषणोत्तरपदकर्मधारयः विशेषणोभयपदकर्मधारयः उपमानपूर्वपदकर्मधारयः उपमानोत्तरपदकर्मधारयः अवधारणापूर्वपदकर्मधारयः पुनः सम्भावनापूर्वपदकर्मधारयः पुनः मध्यमपदलोपः कर्मधारयः पुनः मयूरविंशकादीः कर्मधारयः एवं भेदाः भवन्ति पुनः द्विगुः तत्रापि भेदत्रयं वर्तते तत्र समाहारद्विगुः तद्धितार्थद्विगुः पुनः उत्तरपद
द्विगुः इत्येव. तथैव नञ् प्रभृतयः इत्यत्रापि भेदाः नञ् समासः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः एवं भेदाः भवन्ति. अत्र अस्माकं पाठ्यक्रमे प्रायशः केषाञ्चन समासानां उल्लेखः न दृश्येत, परन्तु अत्र अस्यां कक्षायां सर्वेषामपि न्यूनातिन्यूनं एकमेव वा उदाहरणं वयं पश्यामः. सो अत्र प्रश्नाः सन्ति वा? इदानीम् अग्रे वयं प्रत्येकं समासस्य अपि उदाहरणं, पुनः तत्समासस्य अपि लक्षणं किम्, उदाहरणं किम् अस्ति, पुनः तत्र विशिष्टनियमाः ये केऽपि सन्ति वा इति वयं पश्यामः. अत्र यथा मया पूर्वम् उक्तम्, अस्यां कक्षायाम् इत्युक्ते गीताप्रवेशप्रथमभागे केवलं परिचयः इति भवति इति कारणेन सर्वविधसमासस्य अपि वयं परिचयं प्राप्नुमः. अत्र प्रथमं सामान्यः तत्पुरुषसमासः. तत्र भेद सप्तभेदाः सन्ति. अत्र पश्यामश्चेत् प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी, षष्ठी, सप्तमी एते शब्दाः अस्माभिः श्रुताः एव विभक्तिभेदेषु. अत्र विभक्तिः अपि प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः इत्येवमेव भवति. अत्रापि तत्समाननामानि एव अत्रापि सन्ति, अतः ज्ञातुं शक्नुमः अत्र काचित् विभक्तिभेदः वर्तते. अत्र तेन विभक्तिभेदेन अत्र समासस्य भेदः, समासस्य लक्षणं भवति इति जानीमः. इत्युक्ते अत्र सप्त तत्पुरुष सामान्यतत्पुरुषसमासभेदाः सन्ति. ते भेदाः विभक्ति अनुगुणम् अस्माभिः विविच्यते इति जानीमः. अत्र उदाहरणानि अस्माकं पुस्तके एव सन्ति. अत्र विग्रहवाक्यम्, अत्र प्रथमतया विग्रहवाक्ये पूर्वपदं यदस्ति तस्य पदस्य, अत्र तत्पुरुष सामान्यतत्पुरुषसमासे नियमद्वयं वर्तते. प्रथमः नियमः, अत्र उत्तरपदं पूर्वपदम् इति भवति विग्रहवाक्ये. तत्र द्वयोः पदयोः विभक्तिः समाना न भवति. विग्रहवाक्ये द्वयोः पदयोः विभक्तिः समाना न भवति. अयं प्रथमः नियमः. द्वितीयः नियमः, प्रथम इत्युक्ते पूर्वपदस्य विभक्ति अनुगुणं समासभेदः निर्णीयते. अतः समासभेदः कथं निर्णीयते? अत्र पूर्वपदं यदस्ति तदनुगुणं, तत्र पूर्वपदस्य या विभक्तिः अस्ति तदनुगुणं तत्र सामान्यतत्पुरुषसमासभेदः अस्माभिः निर्णीयते. तथा द्वयोः पदयोः अपि समानविभक्तित्वं न भवति. अत्र उदाहरणमस्ति, द्वितीयादारभ्य अहं वदामि, अनन्तरं प्रथमा तत्पुरुषसमासस्य विषये अधिकं वक्ष्यामि. अत्र द्वितीया तत्पुरुषसमासे ग्रामं गतः इति विग्रहवाक्यम्. अतः अत्र समस्तपदं ग्रामगतः इति, समस्तपदं ग्रामं गतः इति विग्रहवाक्यम्. अत्र ग्रामगतः इत्यस्य अर्थः वन् वेण्ट् टु विलेज्, ग्रामं गतः इति. अत्र ग्राम इति पूर्वपदं, गत इति उत्तरपदम्. अत्र पूर्वपदस्य विभक्तिः द्वितीया विभक्तिः, अतः द्वितीया तत्पुरुषसमासः इति उच्यते. तथैव गतः इति, गतः तथा ग्राम द्वयोः शब्दयोः विभक्तिः भिन्ना वर्तते. ग्रामम् इति द्वितीया, गतः इति प्रथमा. अस्तु, तथैव तृतीया तत्पुरुषसमासे उदाहरणं विद्यया मान्यः. अत्र पश्यामः, विद्यामान्यः इति समस्तपदं. विद्यया पूर्वपदस्य तृतीया विभक्तिः भवति. तथैव देशहितम्, अतः तृतीया तत्पुरुषसमासः, पुनः अग्रे देशहितं, देशाय हितम् इति. तत्र पुनः देशाय इति पूर्वपदस्य चतुर्थी विभक्तिः, अतः चतुर्थी तत्पुरुषसमासः.
तथैव चोरभयम् इत्यस्य समस्तपदस्य विग्रहवाक्यं चोरात् भयम्. अत्र चोरात् पूर्वपदस्य पञ्चमी विभक्तिः, अतः पञ्चमी तत्पुरुषसमासः. तथैव देवालयः, तत्र देवस्यालयः इति विग्रहवाक्ये देवशब्दस्य देवपुरुषशब्दस्य षष्टिविभक्तिः इति कारणेन षष्टि तत्पुरुषसमासः इति उच्यते. तथैव दानशूरः इत्यत्र दाने शूरः, अत्रापि दाने पूर्वपदस्य सप्तमी विभक्तिः भवति, अतः सप्तमी तत्पुरुषः इति उच्यते. अस्तु, अतः ग्रामं गतः, विद्यया मान्यः, देशाय हितं, चोरात् भयं, देवस्य आलयः, दाने शूरः. अत्र समस्तपदानि ग्रामगतः, विद्यामान्यः, देशहितं, चोरभयं, देवालयः, दानशूरः इति. अत्र पुनः प्रथमा तत्पुरुषे अत्र किं भवति, अर्धं दिनस्य इति उदाहरणम्. अर्धदिनम् इति अस्माभिः बहुवारं प्रयुक्तं पदं भवति अर्धदिनम्. अत्र विग्रहवाक्यम् अर्धं दिनस्य. अत्र विशेषः, अत्र यत् सर्वत्रापि ग्रामगतः, विद्यामान्यः, अत्र सर्वत्रापि उत्तरपदस्य प्राधान्यं वर्तते. परन्तु प्रथमा तत्पुरुषे अत्र अर्धदिनम् इत्यत्र पूर्वपदस्य प्राधान्यं वर्तते. इत्युक्ते अर्धदिनम् इत्यत्र अर्धस्य एव प्राधान्यं, दिनस्य न भवति. दिनस्य अर्धम् अत्र अर्धस्य एव प्राधान्यं भवति. परन्तु अत्र विशेषनियमः कश्चन वर्तते इति कारणेन अर्धशब्दस्य पूर्वत्वं भवति. अतः समस्तपदे अर्धशब्दः पूर्वपदं भवति. अतः अर्धदिनम् इति श्रूयते अस्माभिः. सो एतानि सामान्य उदाहरणानि भवन्ति सर्वेषां समासानां. पुनः इदानीं किञ्चित् विस्तारेण वयं प्रत्येकं समासस्य अपि वयं पश्यामः. अत्र प्रश्नाः सन्ति वा? हरि ओम् महोदय, द्वितीया तत्पुरुषतः सप्तमी षष्ठी तत्पुरुषपर्यन्तं, षष्टि टु त्रि सप्तमी तत्पुरुषपर्यन्तं उत्तरपदस्य उत्तरपदं सर्वे प्रथमाविभक्त्यौ विभक्त्याम् अस्ति अत्र सः एव नियमः. अत्र कः प्रश्नः, अयमेव प्रश्नः? न, फ्रम् द्वितीया टु सप्तमी द उत्तरपदम् इस् आल्वेस् इन् प्रथमा विभक्ति एण्ड् ओन्लि इन् द प्रथमा तत्पुरुष इट् इस् इन् द षष्टि विभक्ति. इस् इट् अट् वे? नो, एक्चुलि ईवन् द प्रथमा विभक्ति प्रथमा तत्पुरुषे आल्सो अर्धं दिनस्य आक्चुवल् विग्रहवाक्यं मीन्स् दिनस्य अर्धम् इत्येव भवति. ओ, उदाहरणं कार्यालयः दिनस्य अर्धम् उद्घाटितः भवति. सो अर्धं देर् इस् आल्सो प्रथमा विभक्ति, प्रथमा ओन्लि, बट् जस्ट् बिकास् आफ् सम् स्पेशल् रूल् द अर्धं बिकम्स् द पूर्वपदम्. ओके, बट् इन् आल् केसेस् देन् उत्तरपदं विल् बी इन् प्रथमा विभक्ति. करेक्ट्, दट्स् बिकास् इट्स् अ सामान्य समासनियमः भवति प्रथमान्तेन विग्रहः वक्तव्यः इति. धन्यवादः. That I did not understand correctly. Prathama. Okay. It's the same. Dinasya ardham ityeva vigraha vakyam. Paranta atra purvapadam ardha shabdaha bhavati iti karanena parivartitam atra. Now I got it. That's all for today. Thanks for watching this video online. For any queries to interact with teachers or co-students, please log into forum.sanskrit.today and subscribe to this channel Sanskrit.today to watch more videos like this. Share this video with your friends and interested people are good. And make use of the comment section below the video if you
below the video to post any suggestions or feedback about this session. And click on the like button of this video if you like this. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.